किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव
ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः
सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम्
हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया
किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान्
ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम्
दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः
सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते
धत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम्
हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया
किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव
ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं
दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः
सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् धृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते
हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हि मकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम्
हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया మా వీడియో మీకు నచ్చినట్లయితే కిందనున్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి పక్కనే ఉన్న గంట సింబల్ నొక్కండి.